व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुष्पत्ले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः प्रचलति। अद्य प्रथमयोः पूर्वसवर्णा इति सूत्रस्य व्याख्यानं जायमानं विद्यते। काशिकाकारः सूत्रमेतद्व्याचक्षाणः कथयति। अत्र अकस्सवर्णे दीर्घ इति सूत्रात् अकः इति दीर्घ इति अनयोः पदयोः अत्र अनुवर्तनं भवति। प्रथमः शब्दः विभक्ति विशेषे रूढः, व्यक्ति विशेषस्य प्रतिपादिका भवति। तत्साहचर्यात् द्वितीया इत्यपि शब्दः तथैव विभक्तिवाचकः भवति। एवं अत्र तस्यां प्रथमायां द्वितीयायां च विभक्तौ अर्थात प्रथमा संबंधिनी अचिपरे द्वितीया विभक्ति संबंधिनी अचिपरे अका पूर्वपरयोः स्थाने पूर्वसवर्ण दीर्घ एकादेशः भवति इति सूत्रार्थः सम्पद्यते। अर्थात अकः यदा प्रथमा विभक्ति संबंधी अच परे भवति अथवा द्वितीया संबंधी अच परे भवति तदा पूर्वपरयोः स्थाने पूर्वसवर्ण दीर्घ एकादेशः भवति। यथा अग्नि वायु वृक्षाः प्लक्षाः वृक्षान् प्लक्षान्। यथा अग्नि इति अग्नि शब्दात् प्रथमा द्विवचने औ इति विभक्ति एवं वायु शब्दात् अत्रापि प्रथमा द्वितीयवचने औ इति परे अत्र पूर्वसवर्ण दीर्घे कृते सति अत्र वा अग्नि वायु इति भवति। एवं वृक्षाः प्लक्षा इत्यत्र बोध्यम्। अत्र जस् विभक्तौ परे प्रथमो पूर्वसवर्ण दीर्घे सति वृक्षाः प्लक्षाः इति रूपं निष्पद्यते। तथैव वृक्षान् प्लक्षान् इत्यपि बोध्यम्। अतो गुणे इति यत् आकारे पररूपं तत् अकाः सवर्णे दीर्घत्वमेव बाधते न तु पूर्वसवर्ण दीर्घत्वम्। प्रश्नः भवति यत् अतो गुण इति सूत्रं बाधकं भवति दीर्घस्य, तर्हि अत्रापि यदा वृक्ष जस् प्लक्ष अस जस् अत्र जकारस्य संज्ञां जातायां प्लक्ष अस इत्यवस्थायां प्राप्तं प्रथमयोः पूर्वसवर्णः इति सूत्रेण दीर्घम् अतो गुणे इत्यनेन बाधस्य सत्वात् वृक्षः प्लक्षा इत्येव रूपं स्यात्। वृक्षाः प्लक्षा इति रूपं न स्यात्। यतो हि अतो गुणे इति सूत्रं दीर्घस्य अपबाधः वर्तते। एतद्विषये काशिकाकारः प्रतिपादयति। अतो गुणिति यत् आकारे परे पररूपं तत् अका सवर्णे दीर्घत्वमेव बाधते। अर्थात अका सवर्णे दीर्घ इत्यस्य बाधकः भवति। प्रथमयोः पूर्वसवर्ण इत्यस्य बाधकः न भवति, न तु पूर्वसवर्ण दीर्घस्य। कथं? पुरस्ताद् बाधाः अनन्तरान् विधीन् बाधन्ते नोत्तरान्। अर्थात पूर्व पठिता ये अबाधाः ते अनन्तरान् अव्यवहितान् विधीन् बाधन्ते नोत्तरान् अर्थात उत्तरान् व्यवहितान् विधीन् न बाधन्ते इत्यर्थः। तेन अनेन सूत्रेण
किं भवति यत् अत्र अतो गुणे इति यत् सूत्रं वर्तते तत् अपवादसूत्रं भवतु नाम तर्हि अनन्तरं यत् दीर्घविधायकं सूत्रं वर्तते तद् वर्तते अकासवर्णे दीर्घ इति। अतः तस्यैव बाधकं स्यात्। प्रथमेव पूर्वसवर्ण इति सूत्रस्य बाधकः न स्यात् तस्य व्यवहित उत्तरस्य सत्त्वात्। एवं रीत्या अत्र एतत् सूत्रस्य बाधः न भवति। फलतः अत्र पूर्वसवर्णे दीर्घे कृति वृक्षाः वृक्षाः वृक्षान् वृक्षान् इत्येव रूपं निष्पद्यते अनेन निश्चीयते। प्रश्नः भवति अत्र प्रथम द्वितीय संबंधयोः अचि परे इत्युक्तं वर्तते। अचि इत्यस्य कथनस्य का आवश्यकता? तदा उच्यते वृक्षः वृक्षः। अत्र वृक्षशब्दात् प्लक्षशब्दात् सुविभक्तौ सत्यां यद्यपि प्रथमा विभक्तिः वर्तते तथापि अत्र अच् नास्ति इति कृत्वा पूर्वसवर्णदीर्घस्य प्रवृत्तिः न भवति। एवमेव अकः परे एव प्रथमा द्वितीया सम्बन्धी अच् भवतु। नावौ इत्यत्र तथा नास्ति। अत्र नौ इति ओकारान्त औकारान्तः शब्दः। तस्मात् औ इति प्रथमा द्वितीया वा सम्बन्धी अच् परे तत्र पूर्वसवर्ण दीर्घस्य प्रवृत्ति अत्र न भवति। तो एवं अत्र एवं एतस्य व्याख्यानं जातं वर्तते। प्रश्नः भवति पूर्वसवर्णग्रहणं किमर्थं कृतं? केवलं सवर्णदीर्घः इत्येव अस्तु। तदा उच्यते अग्नि इत्यत्र पक्षे परसवर्णो मा भूत्। यतो हि परसवर्णौ सवर्णे सत्यपि अत्र किं स्यात्? अग्नौ इति रूपं स्यात्। इष्यते अग्नि इति परसवर्णो न भवेत् एतदर्थम् अत्र क्रियते। एवं दीर्घग्रहणं किं? त्रिमात्रे स्थानिनि त्रिमात्रादेशनिवृत्त्यर्थम्। त्रिमात्रे स्थानिनि त्रिमात्रकः आदेशः न स्यात् आन्तरतम्यात्। एतदर्थमत्र दीर्घः इति कृतः। दीर्घः एव भवति न तु अत्र त्रैमात्रिकः। यथा वृक्ष औ तत्र अग्नि औ इत्यत्र अग्निघटकः इकारः एकमात्रिकः, औ इत्यत्र द्विमात्रिकः। आन्तरतम्यात् अत्र पूर्वसवर्णः प्लुतः स्यात्, स न भवेत् इति कृत्वा अत्र दीर्घग्रहणं कृतं वर्तते। तो एवं एतत् सूत्रस्य व्याख्यानं काशिका ग्रन्थे जातम्। अधुना वयं तत्र पश्यामः यत् कीदृशः विचारः महाभाष्ये सञ्जातः। महाभाष्यकारः कथयति प्रथमयोः इत्युच्यते कयोरिदं प्रथमयोर्ग्रहणम्। अत्र यतोहि प्रथमयोः इत्युक्तं वर्तते, तत्र किमपि अन्यत् नोक्तं येन प्रथमयोः इत्यनेन ज्ञानं स्यात् यत् एतस्य अयमेव अर्थः वर्तते। तदा उच्यते यत् अत्र विकल्पः भवति। प्रथमयोः इत्युच्यते कयोरिदं प्रथमयोर्ग्रहणम्। किं विभक्त्योः ग्रहणं भवेत्? आहुष्युत् प्रत्यययोः। प्रत्यययोः ग्रहणं भवेत्, विभक्त्योर्वा ग्रहणं भवेत् इति आशंका भवति। तत्र अत्र कैयटः अपि तथा बोधयति एतद् विषये। यतो हि अत्र प्रथमशब्दः सन्निवेश विशेषापेक्षः अभिधेये वर्तते। तत्र विशेषस्य निश्चयः नास्ति इति कृत्वा कयोरिदं प्रथमयोर्ग्रहणम् इति प्रश्नः भवति। यद्यपि
धातुनिपातीनामपि प्राथम्य संभवात् विशेष विषयः प्रश्नः अत्र नोत्पद्यते। तथापि दीर्घाजसि च इति निर्देशस्य सत्वात् धात्वादीनामपि अग्रहणात् विभक्त्योः प्रथमयो प्रत्ययोर्वा ग्रहणे अत्र पुनः प्रतिषेधः उपपद्यते न तु धात्वादीनाम् अन्यतम ग्रहणे। यद्यपि शंका भवति सामान्य ग्रहणे प्रतिषेधोपत्तो लिंगानुपत्ति, अर्थात सामान्य ग्रहणे प्रतिषेधोपत्तो लिंगस्य अनुपत्तिः भवति। तदा कैयटः कथयति एवं नास्ति, प्रथमयोरिति कस्यचिदेव विशेषस्य ग्रहणं न तु यौगपत्येन सर्वेषां विशेषाणां ग्रहणम्। सर्वभक्ति विशेषस्य सर्वविशेष विषयस्य सन्निवेशापेक्षस्य प्राथम्यस्य युगपत् बुद्ध्या अपेक्षितुम् अशक्यत्वात्, अर्थात एकदैव तत्र बुद्ध्या सर्वम् अपेक्षितं न भवितुमर्हति। प्रतिनियत विशेषालंबित्वात् प्राथम्य ज्ञानस्य प्रतिनियत विशेषालंबित्वं भवति प्राथम्य ज्ञानस्य तत्र प्रसिद्ध्याश्रयणं विभक्ति ग्रहणम् आशंकितम्। कथं प्रातिपदिकार्थ इत्यादौ विभक्ति ग्रहणस्य प्रसिद्धत्वात्, अंतरंगत्वात् प्रत्ययग्रहणम् आशंकितम्। अंतरंगत्वात् प्रत्ययग्रहणस्यापि आशंका भवितुमर्हति। कथं प्रत्ययस्य हि प्रथमत्वम् अंतरंगम्, त्रिकस्य तु बहिरंगम्। तत्र प्रथम साहचर्यात् प्राथम्यारोपेण द्वितीयस्य प्रथम शब्देन अभिधानम्, यथा अर्धर्चाः पुंसि च इति गोमयादीनाम् अर्धर्च शब्देन ग्रहणं भवति, तथैव अत्रापि भवति। तेन प्रथमयोः इत्यत्र प्रथम द्वितीययोः इति अर्थः सम्पद्यते। अत्र एतद्विषये भाष्यकारः उत्तरति विभक्त्योरित्याह, प्रथमयोः इत्यनेन विभक्त्योः एव ग्रहणं भवति, अर्थात् प्रथम द्वितीययोः विभक्त्योः। कथं ज्ञायते यद् विभक्त्योरेव ग्रहणं भवति? उच्यते अचि इति वर्तते, अचि इत्यस्य अनुवृत्तिर्भवति अत्र। अतः प्रथम द्वितीययो रचि इत्यर्थः तस्य निष्पद्यते। न च अजादि प्रथमौ प्रत्ययौ स्तः, प्रथमौ प्रत्ययौ अजादि न स्तः, अतः अत्र प्रत्ययस्य ग्रहणं न भवति। अत्र एतद्विषयेऽपि कैयटः कथयति यत् प्रथमो इति विशेष्यं तद्विशेषणम् अचि इति, तेन अजाद्योः प्रथमयोः इह ग्रहणं न च सुशब्दः अजादिर्भवति नासौ प्रथम शब्देन गृह्यते। विभक्त्योस्त्वजादित्वं संभवति इति तयोरेव ग्रहणम्। यद्यपि प्रथमे त्रिके सुशब्दस्य अजादित्वात् संभवः, तथापि अवयवान्तरद्वारकः त्रिकस्य अजादि विपदेश इति अजाद्योः प्रथमयोः इति सम्बन्धोपपत्तिः भवति। प्रत्यययोः इति ग्रहणे तु सुशब्दस्य अनजादित्वात् औजसोश्च अप्राथम्यात् प्रथमयोः अजाद्योरित्यनेन सम्बन्धस्य स्वरूपं न भवितुमर्हति इति कृत्वा अत्र प्रथमयोः इत्यनेन अजाद्योः इति विशेषणस्य सत्वात् प्रत्ययस्य ग्रहणं न भवति। अग्रे तावत् उच्यते ननु चैवं विज्ञायते अजादौ यौ प्रथमौ, अजादीनां वा यौ प्रथमौ, अजादी यौ प्रथमौ, यौ अजादौ प्रथमौ, अथवा अजादीनां वा यौ प्रथमौ, तयोर्ग्रहणं स्यात्। तत्र इत्थं परिकल्प्यते चेत् तर्हि का हानिः? अत्र विषये भाष्यकारः समादधाति
यत्तर्हि तस्मात् छसोरः पुंस इत्यनुक्रान्तं पूर्वसवर्णं प्रतिनिर्दिशति तज्ज्ञापयति आचार्यः विभक्त्योर्ग्रहणम्। अर्थात तस्मात् छसोरः पुंस में तस्मात् इत्यनेन पूर्वसवर्ण दीर्घस्यैव ग्रहणं भवति। पूर्वसवर्ण दीर्घात् परः यः शसः सकारः तस्य न स्यात् इति सूत्रार्थः। तेन तस्मात् छसोनः पुंस इत्यनुशासन अनुक्रान्तं यत् पूर्वसवर्णं प्रतिनिर्दिशति तज्ज्ञापयति आचार्यः। अत्र प्रथमयोः इत्यनेन विभक्त्योरेव ग्रहणं भवति न तु प्रत्यययोः। पुनः प्रश्नः भवति तर्हि अत्र सुपि इति सम्बन्धः स्यात् अथवा सुपीति वर्तते। तेन प्रथमयोः यतो हि वाव सुप्यापि शरैः इत्यतः सुपि इत्यस्य अनुवृत्तिः अत्र भवितुमर्हति। तत् दीर्घाद्यश्च इति प्रतिषेधात् लिङ्गात् सुपः परिग्रहे सिद्धेषु ग्रहणानुवृत्त्या सुपां प्रसिद्धः यः धर्मः स परिगृह्यते। तो सुपः विभक्तिश्च इत्यत्र त्रीणि इत्यनुवृत्त्या त्रिकस्य विभक्तित्वं प्रसिद्धः। सुधर्म इति विभक्तेर्ग्रहणं सम्पत्स्यते एवं प्रतिपादितं भवति। तर्हि किं करणीयम् एतद्विषये इति प्रश्नः उदेति। तदा अत्र भाष्यकारः समादधाति अथ किमर्थं पूर्वसवर्णदीर्घः अविपूर्वत्वं चोच्यते न प्रथमयो पूर्वसवर्ण इत्येव सिद्धम्। अर्थात पूर्वसवर्ण दीर्घः किमर्थं क्रियते। अमि विषये तथा नास्ति यतो हि अमि पूर्वः इति सूत्रं वर्तते। अमि विषये स पूर्वरूपं विदधाति। न प्रथमयोः पूर्वसवर्ण इत्येव सिद्धं प्रथमसवर्ण इत्येव सिद्धम् इति वक्तुं न शक्यते। कथं न सिद्ध्यति। प्रथमयोः पूर्वसवर्ण इत्युच्यमानेऽपि अन्यपि दीर्घः प्राप्नोति वृक्षं प्लक्षं। पूर्वसवर्ण दीर्घः अत्र प्रथमपूर्वसवर्ण इत्युच्यते अं विषयेऽपि तर्हि दीर्घः स्यात्। तेन वृक्षां प्लक्षाम् इति रूपं स्यात्। इष्यते वृक्षं प्लक्षम् इति उच्यते। अयं दोषः नास्ति। यत् पूर्वस्मिन् योगे दीर्घग्रहणं तदुत्तरत्र निवृत्तम्। अर्थात् पूर्वयोगे यद् दीर्घग्रहणं कृतं पूर्वयोगे नाम आकाशसवर्णे दीर्घः इति सूत्रे यद् दीर्घग्रहणं कृतं तदुत्तरत्र अथा इत्यस्मिन् सूत्रे निवृत्तं भवति। तदा एवमपि इदमि पूर्वसवर्णग्रहणं क्रियते तेन अन्यपि पूर्वसवर्णः स्यात् तर्हि वृक्षं प्लक्षम् इति भवतु नाम। तदा उच्यते पूर्वसवर्णः प्रसज्येत् वृक्षं प्लक्षम् अत्र द्विमात्रः प्राप्नोति दीर्घे सति। उच्यते नैष दोषः। सवर्णग्रहणं न करिष्यते यदि केवलम् अत्र पूर्वः स्यात् इत्युच्यते। पूर्वः स्यात् इत्युच्यमाने यः पूर्वः वर्तते स भवति। सवर्णग्रहणं न करिष्यते। तदा प्रश्नः भवति यदा सवर्णग्रहणं न क्रियते तर्हि व्यवस्था कथं स्यात्। कथं व्यवस्था अत्र भवितुमर्हेत्। उच्यते आन्तर्यतः सादृश्यात् व्यवस्था भवितुमर्हति। कथं यदा अग्नि वायु अत्र अग्नि इति औ इति वायु इति औ इति वर्तते। अत्र आन्तर्यतः अत्र दीर्घः भवति अग्नि इति वायु इति। तदा उच्यते एवं नास्ति। आन्तर्यतः अत्र त्रिमात्रः प्राप्नोति। यतो हि अग्निघटकः इकारः एकमात्रिकः औघटकः औकारः द्विमात्रिकः। आन्तर्यातात् त्रिमात्रिकः स्यात्। इष्यते द्विमात्रिकः एव। एवं वृक्षं प्लक्षम् अत्र द्विमात्रिकः आदेशः स्यात्। अतः एतेषु स्थलेषु तत्तत् कार्यसिद्ध्यर्थम् अत्र सवर्णग्रहणं कर्तव्यमेव। तस्मात् सवर्णग्रहणं कर्तव्यम्। तस्मिंश्च क्रियमाणे दीर्घग्रहणम् अनुवर्तते। यदा सवर्णग्रहणं क्रियते तदा दीर्घग्रहणस्यापि अनुवृत्तिर्भवति। अकः प्रथम द्वितीयो वचि पूर्वसवर्णदीर्घः इति अर्थः निष्पद्यते। तो तस्मिन् दीर्घग्रहणे अनुवर्तमाने अमि पूर्वः इत्यपि वक्तव्यं भवति। अर्थात् एतस्यापि आवश्यकता वर्तते एव। अन्यथा वृक्षं प्लक्षम् इत्यत्र दीर्घस्य प्रसक्तिः स्यात्। तो एवं सर्वस्य कार्यस्य सिद्ध्यर्थम्
एतस्मिन् सूत्रे सवर्णग्रहणमपि आवश्यकं दीर्घग्रहणमपि आवश्यकम् अयं पूर्वः इति सूत्रमपि आवश्यकं भवति इति प्रतिपादितम्। तो एवं विचारे संजाते अधुना अपरोपि विचारः आयाति भाष्यग्रन्थे। भाष्यकारः कथयति अथ किमर्थं पृथगुच्यते नेहैवुच्येत प्रथमयोः पूर्वसवर्णोमि च। अर्थात अविपूर्वः इति पृथक् सूत्रं प्रथमयोः पूर्वसवर्णः इति पृथक् सूत्रम् अनयोः सूत्रयोः पृथक् पृथक् ग्रहणस्य का आवश्यकता। एकमेव सूत्रं भवति प्रथमयोः पूर्वसवर्णोमि च इत्येव सूत्रं स्यात्। किमर्थं पृथक् पृथक् सूत्रम् अत्र विहितं वर्तते इति प्रश्नः केनचित् उत्थापितः। भाष्यकारः तं प्रश्नं विचारयति। यदि प्रथमयोः पूर्वसवर्णो दीर्घो भवति अमि च इत्युच्यते तेन अमि अपि दीर्घः प्रसज्येत इति दोषः वृक्षं प्रक्षमति। यतो हि अत्र पूर्वसवर्ण दीर्घः भवति तो अमि च अमि विषये पूर्वसवर्ण दीर्घः स्यात्। तेन वृक्षां प्रक्षाम् इति रूपं स्यात् न तु वृक्षं प्रक्षम् इति। एतदर्थम् अत्र भिन्नतया अमि च इति अपरं सूत्रम् अमि पूर्वः इति अपरं सूत्रं पूर्वसवर्णो दीर्घः इति अपरं सूत्रं वर्तते प्रथमयो पूर्वसवर्णः। उच्यते अत्र तथा दोषः नास्ति नैष दोषः दीर्घग्रहणं निवर्तयिष्यते। अर्थ दीर्घग्रहणस्य आवश्यकता एव न अस्ति दीर्घग्रहणं न भवति। अत्र एव पूर्वसवर्णः प्रसज्येत केवलं पूर्वसवर्णः भवति सवर्णग्रहणमपि न करिष्यते सवर्णग्रहणस्यापि आवश्यकता न भवति केवलं पूर्वः भवति इत्येव उच्यते। प्रश्नः भवति यदि सवर्णग्रहणं न क्रियते पूर्वस्मिन् योगे विप्रतिषिद्धम् यदि पूर्वः न दीर्घः अदीर्घः न पूर्वः इति विचारः स्यात्। पूर्वो दीर्घस्य इति विप्रतिषिद्धम् या पूर्वो स्यात् दीर्घोऽपि स्यात् इति विप्रतिषिद्धं वैपरीत्यं वर्तते। अमि विषये एवं वर्तते। तर्हि अत्र किं करणीयं भवति इति विचारः सम्पद्यते। अत्र यः भाष्यकारः कथितवान् यत् एतद् विषये यत् पूर्वस्मिन् योगे विप्रतिषिद्धं यदि पूर्वः न दीर्घः अथ दीर्घः न पूर्वः इत्यस्य कः आशयः। कैयटः कथयति इति विषये पूर्वव्यक्त्याश्रये अग्नि इत्यादौ पूर्वव्यक्तिः न दीर्घः इति विप्रतिषिद्धं स्यात्। पूर्वो दीर्घः इति आकृत्याश्रये तु उक्त एव दोषः। प्रथमयोः पूर्वः इत्यत्रानुवृत्त्या पूर्वाकृतिः आश्रयिष्यते अमि च इत्यत्र च दीर्घग्रहणनिवृत्त्या व्यक्तिरिति दुर्लभम् एतत् सम्पादितम्। फलतः अत्र किं करणीयम् प्रथमयोः पूर्वसवर्णः अमि च इति उभयोः अत्र करणीयम्। अतएव अत्र उच्यते भाष्यकारेण तस्मात् उभयम् आरब्धव्यम् पृथक् च वक्तव्यम्। अर्थात प्रथमयोः पूर्वसवर्णः इत्यपि सूत्रं पृथक् भवतु अमि पूर्वः इत्यपि सूत्रं पृथक् भवतु एकमेव सूत्रं प्रथमयोः पूर्वसवर्णोमि च इति न करणीयम् इति भाष्यकृता प्रतिपादितम्। अग्रे तावत् भिन्नतया विचारः एतस्य सूत्रस्य विषये भवति। कस्य स विचारः। भाष्यकारः अत्र एकं वार्तिकं तत्र व्याख्याति। तद्वार्तिकं वर्तते प्रथमयोरिति योग विभागः सवर्ण दीर्घार्थः।
अर्थात प्रथमयोः इति एकः योगः अत्र विचार्यते, योग विभागः क्रियते। प्रथमयोः अकः सवर्ण दीर्घो भवति इति तस्य अर्थः भवति। प्रथमयोः यतो अकः सवर्ण दीर्घ इत्यस्य सवर्ण इत्यस्य अनुवृत्तिः स्यात्। प्रथम इति योग विभागः, तो प्रथमयोः अकः, अकः अर्थात अकः प्रथमयोः परयोः सवर्ण दीर्घः भवति। ततः पूर्वसवर्ण, पूर्वसवर्ण दीर्घः भवति अकः प्रथमयोः, अर्थात अकः प्रथम द्वितीय संबंधी अचि परे पूर्वसवर्ण दीर्घः भवति। अत्र एवं प्रथमयोः पूर्वसवर्ण इत्यत्र प्रथमयोः इति एकः योगः, पूर्वसवर्णः इति द्वितीयः योगः। प्रथमयोगस्य अकः प्रथमयोः सवर्ण दीर्घः भवति, पूर्वसवर्णः इत्यस्य अकः प्रथमयोः पूर्वसवर्ण दीर्घः भवति इति अर्थद्वयं निष्पद्यते। प्रश्नः भवति योग विभागः इष्टसिद्ध्यर्थं क्रियते इति नियमः। यत्र इष्टसिद्धिर्नास्ति तत्र योग विभागः न क्रियते। अत्र कथं भूतः इष्टविशेषः यस्य सिद्ध्यर्थम् अत्र योग विभागः क्रियते इति प्रश्नः उदेति। अतएव अत्र प्रश्नः भगवता भाष्यकारेण विहितः, किमर्थः योग विभागः करणीयः? एतस्य उत्तरं भाष्यकारः वदति, सवर्ण दीर्घार्थः, सवर्ण दीर्घ निष्पत्तये अत्र योग विभागः क्रियते। सवर्ण दीर्घत्वं यथा स्यात्, वृक्षाः पृक्षाः वृक्षान् पृक्षान्। सवर्ण दीर्घत्वं नाम प्रथमयोः पूर्वसवर्ण इति सूत्रेण पूर्वसवर्ण दीर्घार्थः अयं योग विभागः कृतः वर्तते, येन उभयत्र स्यात्। तर्हि का हानिः एकस्मिन्नेव योगे? एकस्मिन् योगेऽपि तत्र वृक्षाः पृक्षाः वृक्षान् पृक्षान् इति रूपं सिद्ध्यत्येव, कथं पृथक् पृथक् योगः कृतः वर्तते इत्यपि प्रश्नः उदेति। इति विषये अत्र वार्तिककारः कथयति, एक योगे हि जशशोः पररूपप्रसङ्गः। यदा एकः एव योगः क्रियते प्रथमयोः पूर्वसवर्णः इति, तर्हि वृक्षशस् प्लक्षशस् एवं वृक्षजस् प्लक्षजस् इत्यत्र एङः पदान्तादति, क्षमतां, तत्र अतो गुण इति सूत्रेण अत्र पररूपस्य आपत्तिः आयाति। अतएव उच्यते न चु पूर्वसवर्ण दीर्घत्वं पररूपं बाधिष्यते। पूर्वसवर्ण दीर्घत्वं पररूपं न बाधिष्यते, ननु बाधिष्यते अर्थात तस्य बाधा स्यात्, तेन पूर्वसवर्ण दीर्घः स्यात्। कथं भगवान् कथयति यद् पूर्वसवर्ण दीर्घत्वं पररूपं बाधिष्यते? उच्यते नोत्सहते बाधितुं। पूर्वसवर्ण दीर्घः पररूपं बाधं नोत्सहते। कथं नोत्सहते? किं कारणम्? उच्यते आद्गुण यणादेशयोरपवादा वृद्धि सवर्ण दीर्घ पूर्वसवर्णादेशात् तेषां पररूपं स्वरसन्धिषु इति लम्बायमानं वार्तिकं वर्तते। किमेतस्य वार्तिकस्य तात्पर्यम्? भाष्यकारः एतस्य वार्तिकस्य तात्पर्यं सम्यक्तया प्रस्तौति। सः कथयति, अत्र आद्गुणः यत् सूत्रं वर्तते एवं इको यणच् यत् सूत्रं वर्तते, एतौ द्वावपि सूत्र विशेषौ उत्सर्गौ वर्तेते। अर्थात सामान्य सूत्र विशेषौ एतौ स्तः। अनयोः अपवादः कः भवति? तो अनयोः अपवादः भवति वृद्धि संधि, सवर्ण संधि, सवर्ण दीर्घ संधि, पूर्ण सवर्ण दीर्घ संधि वा। तो एवं रूपेण अत्र एते अत्र सूत्र विशेषाः उपस्थापिताः। यत्र आद्गुणः इति सूत्रम् इको यणच् सूत्रम् इति द्वावपि सूत्र विशेषौ उत्सर्गौ स्तः, सामान्य सूत्र विशेषौ स्तः।
अनयोः अपवादाः भवन्ति। के अपवादाः भवन्ति? वृद्धि संज्ञा विधायकाः न तत्र वृद्धि विधायकं यत् सूत्रं वृद्धिरेचि इति। एवं सवर्ण दीर्घ विधायकत्वं अत्र एवं अत्र किम् अग्रे अस्ति? तो अग्रे वर्तते सर्वेषां पररूपम् अपवादः एतेषां वृद्धेः अपि सवर्णदीर्घस्यापि पुरुषवर्णादेशस्यापि अपवादः भवति। कः? तो पररूपशास्त्रम् अतोगुणिति शास्त्रम् तत्सर्वबाधकं वर्तते। समेषाम् बाधकं वर्तते। समेषां बाधकम् इति सर्वबाधकम्। सर्वबाधकत्वात् अत्र पररूपस्यैव प्राप्तिः स्यात्, अन्येषां प्राप्तिः न स्यात्। किन्तु यदा योग विभागः क्रियते तदा किं भवति? अथ क्रियमाणेऽपि योग विभागे यावता पररूपम् अपवादः कस्मादेव न बाधते। यदा योग विभागः क्रियते तदा पररूपम् अपवादः कस्मादेव न बाधते। पररूपस्य बाधकः अपवादशास्त्रं कथं न भवति? किंच तत्र विशेषः विघ्नः वर्तते। तत्र उच्यते योग विभागः अन्य शास्त्रो निवृत्त्यर्थः। योग शास्त्रम तत्र योग विभागः किमर्थं भवति? अन्य शास्त्र निवृत्त, अन्य शास्त्रस्य निवृत्तये भवति। योग विभागः अन्य शास्त्र निवृत्त्यर्थः विज्ञायते। अर्थात अन्येषां शास्त्राणां निषेधं विधाय योगः एव प्रवर्तते, अन्यः न प्रवर्तते। एवं तेषां तादृशं स्वरूपं वर्तते। अग्रे तावत् वार्तिककारः पुनः वार्तिकं प्रस्तौति। योग विभागो अन्य शास्त्र निवृत्त्यर्थश्चेत् अम्यति प्रसंगः। अर्थात योग विभागः अन्य शास्त्र निवृत्त्यर्थः भवति चेत् तर्हि अम विषये अति प्रसंगः भवति। वृक्ष अम इत्यवस्थायां प्लक्ष अम इत्यवस्थायां अत्र पूर्वसवर्ण दीर्घस्य प्राप्तिर्भवति, पररूपस्य प्राप्तिर्भवति। एवं अत्र यदा योग विभागः अन्य शास्त्र निवृत्त्यर्थः भवति तर्हि आमि अति प्रसंगः। अर्थात अम विषये अत्र अति प्रसंगः स्यात्। तत्रापि दीर्घाधिकः स्यात्। यथैव योग विभागः पररूपं बाधते एवं अयं पूर्वरूपम् अपि बाधेत्। तेन अयं पूर्वम् इति सूत्रं प्रबाध्य अत्र प्रथमो पूर्वसवर्णे दीर्घः इति सूत्रेण दीर्घः एव स्यात् इति प्रश्नः। तदा उच्यते नकाराभावश्च तस्मादित्यन्यतर निर्देशात्। अर्थात वृक्षान् पृक्षान् इत्यत्र नत्वस्य च अभावः। अत्र नत्वं न स्यात् यदा पूर्वसवर्ण दीर्घः इति सूत्रं न क्रियते। तो एवं अत्र उच्यते अनेन यथा योगी अथैव अत्र अयं तस्य बाधकः स्यात्। नकाराभावश्च तस्मादित्यन्यतरस्य निर्देशः नत्वस्य च अभावः वृक्षान् पृक्षान्। अत्र नत्वं न स्यात्। कथं पूर्वसवर्ण दीर्घात् परा एव शासः सकारः तस्य न भवति। यदा पूर्वसवर्ण दीर्घः एव न स्यात् कथं नकारः भवितुमर्हति। नत्वस्य च अभावः वृक्षान् पृक्षान्। किं कारणं? तस्मात् इत्यनन्तर निर्देशात्। तस्मात् अर्थात् पूर्वसवर्ण दीर्घात् परः इत्यस्य अर्थः भवति। तस्मात् इत्यनेन अनन्तरः योगः प्रति निर्दिश्यते। स च कः योगः? प्रथमो परस्य पूर्वसवर्णः इति योगः। तस्य प्रसक्तिः कुत्र भवति? तस्मात् सवनः पुंस इत्यस्य अनन्तरं भवति। अतः एतद् विषये तथा चिन्तनीयं भवति। वृक्षान् पृक्षान् किं तस्मात् इत्यनन्तरं तस्मात् इत्यनेन अनन्तरः यः योगः प्रति निर्दिश्यते प्रथमे पूर्वसवर्णः तस्मात् सवनः पुंस
तदर्थम अत्र विदिता तस्य प्रवृत्ति यथा स्यात् किं पुनः कारणं तस्मादित्यनन्तरो न भवितुमर्हति इति विषये कश्चित् चिन्तयति चेत् तदा उच्यते अत्र इहमाभूत एतान् गांश्चतुरो बलिवर्दान्। एतान् गांश्चतुरो बलिवर्दान् अत्र गांश्चतुरो अत्र लिखति वर्तते। एतान् गांश्चतुरो अत्र औतोम शशोः इत्यनेन आकारः एकादेशः भवति। तेन गांश्चतुरो बलिवर्दान् पश्य इति रूपं जायते। अस्तु तर्ह्येक योग एव एकः योगः भवति। ननु चोक्तम् एक योगी शशो पररूप प्रसंग रूपयोः विशेषः। तो एवं एतद्विषये चिन्त्यते। ननु अस्तु तर्हि एक योग एकः योग एव भवति तत्र। ननु चोक्तम् एक योग हि जशशो पररूप प्रसंगा स्यात्। जशो पररूप प्रसंगा स्यात् उच्यते नैष दोषः। इज ग्रहणं तु ज्ञापकं पररूपा भावस्य। अत्र इज ग्रहणं क्रियते तो इज ग्रहणं पररूपस्य बाधकं भवति इति एवं रूपेण अत्र प्रतिपादितं। कथं भवति? ननु चोक्तम् एक योगे जशो पररूप प्रसंगा इति नैष दोषः। इज ग्रहणं तु ज्ञापकं पररूपा भावस्य यदयं नादिच इति इज ग्रहणं करोति तद् ज्ञाप्यति आचार्यः न जशशोः पररूपं भवति। अतएव तत्र नादिचि इति निषेधः सिद्ध्यते। प्रश्नः भवति कथं कृत्वा ज्ञापकम् अर्थात् ज्ञापनस्वरूपं कथं सिद्ध्यति? उच्यते इज ग्रहणस्य एतत् प्रयोजनम् इह मा भूत वृक्षाः पृक्षाः वृक्षान् पृक्षान् एतेषाम् अत्र ग्रहणं न भवति। कथमिति यथा उक्तमत्र इति ग्रहणस्यैव एतत् प्रयोजनम् इह मा भूत वृक्षाः पृक्षाः अनवाहि। कथं तर्हि समाधानम् एतस्य भवितुमर्हेत्। वृक्षाः पृक्षाः वृक्षान् पृक्षान् इति अत्र पूर्वसवर्ण दीर्घ इत्यस्य प्रसक्तिर्भवति। नादिच इत्यस्य निषेधात्। यदि जशशोः पररूपं स्यात् इच ग्रहणम् अनर्थकं स्यात्। तत्र इच ग्रहणम् अतएव कृतं यत् वृक्षाः पृक्षाः वृक्षान् पृक्षान् अत्र दोषः न स्यात्। तदर्थम् अत्र नादिच इत्यत्र इज ग्रहणं कृतं वर्तते। तो यदा अत्र पररूपम् अत्र स्यात् इज ग्रहणम् अनर्थकं स्यात्। तेन इज ग्रहणं व्यर्थं सत् कल्पयति यत् अत्र पररूपं न भवति। पश्यति तु आचार्यः न जशशोः पररूपं भवति इति ततः इज ग्रहणं करोति। अत्र इज ग्रहणं यत् आचार्यः करोति नादिच इति सूत्रे तेन ज्ञायते यत् जशशोः पररूपम् अत्र न भवति। तदा उच्यते एवं न अत्र इज ग्रहणं व्यर्थं न भवति। तस्य उत्तरसूत्रे अनुवृत्तिः प्रयोजनं वर्तते। नहि तदस्य ज्ञापकम् उत्तरार्थम् एतस्य दीर्घात् जसि च अत्र चकारेण इच् इत्यस्यापि अनुवृत्तिर्भवति। तदा उच्यते यदि उत्तरार्थम् एतस्यात् तत्रैव इज ग्रहणं कुर्वीत्। दीर्घात् जसि जी च इत्येव कुर्यात्। दीर्घात् जसि इचि च एवं कुर्यात्। कथम् अत्र सूत्रे अत्र इज ग्रहणं कृतं वर्तते। यदि उत्तरार्थम् एतस्यात् तत्रैव इज ग्रहणं कुर्वीत्। यहापि तर्हि क्रियमाणं यदि उत्तरार्थं तर्हि ज्ञापकं न भवति व्यर्थाभावात् इति कश्चन प्रतिपादितवान्। तदा उच्यते एवं तर्हि यद्युत्तरार्थम् एतत् स्यात् नैव अयम् इज ग्रहणं कुर्वीत्। अर्थात केवलं उत्तरार्थमेव स्यात् तर्हि एतस्य इज ग्रहणस्य अत्र आवश्यकता न स्यात्।
किन्तु इज्ग्रहणम् अत्र कृतं वर्तते। अतः अत्र उच्यते यदि उत्तरार्थम एतत् स्यात् नैव अयम् इज्ग्रहणं कुर्वत् नापि जस्ग्रहणं कुर्वीत्। उभयोः अत्र आवश्यकता नास्ति। तो एतावत् अयं ब्रूयात् दीर्घात् शशि पूर्वसवर्ण दीर्घा भवति इत्येव सूत्रं स्यात्। दीर्घात् शशि परे पूर्वसवर्ण दीर्घा भवति इत्येव सूत्रं तत्र करणीयं स्यात्। किन्तु अत्र यत् कृतं वर्तते तेन ज्ञायते दीर्घाज्जसि पूर्वसवर्णो दीर्घाच्छसि पूर्वसवर्णो भवति तन्नियमार्थं भविष्यति। दीर्घाच्छस्येव पूर्वसवर्ण दीर्घ अन्यत्र न भवति। किन्तु सः अयम् एवं लघ्यस्य न्यायेन सिद्धे यद् इज्ग्रहणं करोति सूत्रकारः तेन वह ज्ञापयति यत् न जशसोः पररूपं भवति इति। जशसोः पररूपं न भवति। तो एवं रूपेण अत्र शोभनः विचारः भगवता भाष्यकारेण प्रकटितः। अत्रैव विरम्यते। आगामिनि दिने पुनः एतस्य विषये वयं चर्चां करिष्यामः। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।